श्रीगणेशाय नमः। अथ श्री नरकोत्तारण स्तोत्र। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मुच्येत यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन्महाबाहो धर्मात्मन् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओङ्कारात्मन्नमस्तेऽस्तु ऋग्यजुः सामरूपिणे यज्ञात्मने नमस्तेऽस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूतजगत्पते नमस्ते सर्वलोकेश महापुरुषपूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कूटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरात् पाहि मां गरुडध्वज असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भीपाकान्महादेव पाहि मां शरणागतम् अवीचेः कालसूत्राच्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषात् पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इक्षुपीडनकैर्यन्त्रैः पीड्यन्ते यत्र मानवाः देशात् तस्माज्जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालूकदेशश्च शल्मल्यायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचैर्यत्र पाट्यन्ते मानुषा देवदारुवत् तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामे वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशवक्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस। नमस्तेऽस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव। अचला स्याद्यथा कृष्ण तथा कुरु वरप्रद। बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशीर्षवान्। सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पास्यखिलं जगत्। स्थितौ तथा समस्तेभ्यो दोषेभ्यो मां समुद्धर। कृष्णाच्युत हृषीकेश सर्वभूतेश केशव। महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभुं। यमलोकं न पश्येच्च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिर। महापातकजैर्घोरैर्मुच्यते सर्वकिल्बिषैः। आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं। प्राप्नोति च पठेन्नित्यं तद्विष्णोः परमं पदं। भयकान्तारदुर्गेषु तथा संसारसागरात्। सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात्। अन्ते सायुज्यमाप्नोति तद्विष्णोः परमं पदम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं। परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मुच्येत यमलोकैकशासनात्। तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन्महाबाहो धर्मात्मन् पाण्डुनन्दन। अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओङ्कारात्मन्नमस्तेऽस्तु ऋग्यजुः सामरूपिणे। यज्ञात्मने नमस्तेऽस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूतजगत्पते। नमस्ते सर्वलोकेश महापुरुषपूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च। नमस्ते स्वमुखायापि कूटस्थायाक्षराय च। अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे। प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरात् पाहि मां गरुडध्वज। असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भीपाकान्महादेव पाहि मां शरणागतम्। अवीचेः कालसूत्राच्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषात् पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इक्षुपीडनकैर्यन्त्रैः पीड्यन्ते यत्र मानवाः देशात् तस्माज्जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालूकदेशश्च शल्मल्यायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचैर्यत्र पाट्यन्ते मानुषा देवदारुवत् तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामे वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशवक्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेऽस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव। अचला स्याद्यथा कृष्ण तथा कुरु वरप्रद। बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पास्यखिलं जगत् स्थितौ तथा समस्तेभ्यो दोषेभ्यो मां समुद्धर। कृष्णाच्युत हृषीकेश सर्वभूतेश केशव। महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभुं। यमलोकं न पश्येच्च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिर। महापातकजैर्घोरैर्मुच्यते सर्वकिल्बिषैः। आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परमं पदं। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात्। अन्ते सायुज्यमाप्नोति तद्विष्णोः परमं पदम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मुच्येत यमलोकैकशासनात्। तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन्महाबाहो धर्मात्मन् पाण्डुनन्दन। अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओङ्कारात्मन्नमस्तेऽस्तु ऋग्यजुः सामरूपिणे। यज्ञात्मने नमस्तेऽस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूतजगत्पते। नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कूटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरात् पाहि मां गरुडध्वज। असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भीपाकान्महादेव पाहि मां शरणागतम्। अवीचेः कालसूत्राच्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषात् पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इक्षुपीडनकैर्यन्त्रैः पीड्यन्ते यत्र मानवाः देशात् तस्माज्जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालूकदेशश्च शल्मल्यायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचैर्यत्र पाट्यन्ते मानुषा देवदारुवत् तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामे वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशवक्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेऽस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव। अचला स्याद् यथा कृष्ण तथा कुरु वरप्रद। बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पास्यखिलं जगत् स्थितौ तथा समस्तेभ्यो दोषेभ्यो मां समुद्धर। कृष्णाच्युत हृषीकेश सर्वभूतेश केशव। महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभुं। यमलोकं न पश्येच्च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिर। महापातकजैर्घोरैर्मुच्यते सर्वकिल्बिषैः। आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परमं पदं। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात्। अन्ते सायुज्यमाप्नोति। तद्विष्णोः परमं पदम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मुच्येत यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणु राजन् महाबाहो धर्मात्मन् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओङ्कारात्मन्नमस्तेऽस्तु ऋग्यजुः सामरूपिणे यज्ञात्मने नमस्तेऽस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूतजगत्पते नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कूटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरात् पाहि मां गरुडध्वज असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भीपाकान्महादेव पाहि मां शरणागतम् अवीचेः कालसूत्राच्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषात् पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इक्षुपीडनकैर्यन्त्रैः पीड्यन्ते यत्र मानवाः देशात् तस्माज्जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालूकदेशश्च शल्मल्यायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचैर्यत्र पाट्यन्ते मानुषा देवदारुवत् तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामे वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशवक्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेऽस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव। अचला स्याद् यथा कृष्ण तथा कुरु वरप्रद। बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशीर्षवान्। सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पास्यखिलं जगत् स्थितौ तथा समस्तेभ्यो दोषेभ्यो मां समुद्धर। कृष्णाच्युत हृषीकेश सर्वभूतेश केशव। महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभुं। यमलोकं न पश्येच्च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिर। महापातकजैर्घोरैर्मुच्यते सर्वकिल्बिषैः। आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परमं पदं। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात्। अन्ते सायुज्यमाप्नोति तद्विष्णोः परमं पदम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मुच्येत यमलोकैकशासनात्। तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन्महाबाहो धर्मात्मन् पाण्डुनन्दन। अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओङ्कारात्मन्नमस्तेऽस्तु ऋग्यजुः सामरूपिणे। यज्ञात्मने नमस्तेऽस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूतजगत्पते। नमस्ते सर्वलोकेश महापुरुषपूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च। नमस्ते स्वमुखायापि कूटस्थायाक्षराय च। अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे। प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरात् पाहि मां गरुडध्वज। असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भीपाकान्महादेव। पाहि मां शरणागतम्। अवीचेः कालसूत्राच्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषात् पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इक्षुपीडनकैर्यन्त्रैः पीड्यन्ते यत्र मानवाः देशात् तस्माज्जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालूकदेशश्च शल्मल्यायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचैर्यत्र पाट्यन्ते मानुषा देवदारुवत् तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामे वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशवक्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेऽस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव अचला स्याद् यथा कृष्ण तथा कुरु वरप्रद। बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पास्यखिलं जगत् स्थितौ तथा समस्तेभ्यो दोषेभ्यो मां समुद्धर। कृष्णाच्युत हृषीकेश सर्वभूतेश केशव महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभुं यमलोकं न पश्येच्च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिर महापातकजैर्घोरैर्मुच्यते सर्वकिल्बिषैः। आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परमं पदं। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात्। अन्ते सायुज्यमाप्नोति तद्विष्णोः परमं पदम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मुच्येत यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणु राजन् महाबाहो धर्मात्मन् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओङ्कारात्मन्नमस्तेऽस्तु ऋग्यजुः सामरूपिणे यज्ञात्मने नमस्तेऽस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूतजगत्पते नमस्ते सर्वलोकेश महापुरुषपूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च। नमस्ते स्वमुखायापि कूटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरात् पाहि मां गरुडध्वज। असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भीपाकान्महादेव पाहि मां शरणागतम्। अवीचेः कालसूत्राच्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषात् पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इक्षुपीडनकैर्यन्त्रैः पीड्यन्ते यत्र मानवाः देशात् तस्माज्जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालूकदेशश्च शल्मल्यायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचैर्यत्र पाट्यन्ते मानुषा देवदारुवत् तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामे वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशवक्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेऽस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव। अचला स्यात् यथा कृष्ण तथा कुरु वरप्रद। बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पास्यखिलं जगत् स्थितौ तथा समस्तेभ्यो दोषेभ्यो मां समुद्धर। कृष्णाच्युत हृषीकेश सर्वभूतेश केशव। महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभुं। यमलोकं न पश्येच्च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिर। महापातकजैर्घोरैर्मुच्यते सर्वकिल्बिषैः। आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परमं पदं। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात्। अन्ते सायुज्यमाप्नोति तद्विष्णोः परमं पदम्। नारायणं नमस्कृत्य। नरं चैव नरोत्तमां देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमां परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मुच्येत यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन् महाबाहो धर्मात्मन् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओङ्कारात्मन्नमस्तेऽस्तु ऋग्यजुः सामरूपिणे यज्ञात्मने नमस्तेऽस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूतजगत्पते नमस्ते सर्वलोकेश महापुरुषपूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कूटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरात् पाहि मां गरुडध्वज असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भीपाकान्महादेव पाहि मां शरणागतम् अवीचेः कालसूत्राच्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषात् पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इक्षुपीडनकैर्यन्त्रैः पीड्यन्ते यत्र मानवाः देशात् तस्माज्जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालूकदेशश्च शल्मल्यायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचैर्यत्र पाट्यन्ते मानुषा देवदारुवत् तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामे वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशवक्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेऽस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव अचला स्यात् यथा कृष्ण तथा कुरु वरप्रद। बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशीर्षवान्। सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पास्यखिलं जगत् स्थितौ तथा समस्तेभ्यो दोषेभ्यो मां समुद्धर। कृष्णाच्युत हृषीकेश सर्वभूतेश केशव। महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभुं। यमलोकं न पश्येच्च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिर। महापातकजैर्घोरैर्मुच्यते सर्वकिल्बिषैः। आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परमं पदं। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात्। अन्ते सायुज्यमाप्नोति तद्विष्णोः परमं पदम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मुच्येत यमलोकैकशासनात्। तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन्महाबाहो धर्मात्मन् पाण्डुनन्दन। अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओङ्कारात्मन्नमस्तेऽस्तु ऋग्यजुः सामरूपिणे। यज्ञात्मने नमस्तेऽस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूतजगत्पते। नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च। नमस्ते स्वमुखायापि कूटस्थायाक्षराय च। अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे। प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरात् पाहि मां गरुडध्वज। असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भीपाकान्महादेव पाहि मां शरणागतम्। अवीचेः कालसूत्राच्च। पाहि मां दुःखनाशन। सूच्यागारादम्बरीषात् पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इक्षुपीडनकैर्यन्त्रैः पीड्यन्ते यत्र मानवाः देशात् तस्माज्जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालूकदेशश्च शल्मल्यायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचैर्यत्र पाट्यन्ते मानुषा देवदारुवत् तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामे वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशवक्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेऽस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव अचला स्याद् यथा कृष्ण तथा कुरु वरप्रद। बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पास्यखिलं जगत् स्थितौ तथा समस्तेभ्यो दोषेभ्यो मां समुद्धर। कृष्णाच्युत हृषीकेश सर्वभूतेश केशव महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभुं यमलोकं न पश्येच्च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिर। महापातकजैर्घोरैर्मुच्यते सर्वकिल्बिषैः। आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परमं पदं। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात्। अन्ते सायुज्यमाप्नोति तद्विष्णोः परमं पदम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मुच्येत यमलोकैकशासनात्। तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणु राजन्महाबाहो धर्मात्मन् पाण्डुनन्दन। अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओङ्कारात्मन्नमस्तेऽस्तु ऋग्यजुः सामरूपिणे। यज्ञात्मने नमस्तेऽस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूतजगत्पते नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च। नमस्ते स्वमुखायापि कूटस्थायाक्षराय च। अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसी श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरात् पाहि मां गरुडध्वज। असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भीपाकान्महादेव पाहि मां शरणागतम्। अवीचेः कालसूत्राच्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषात् पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इक्षुपीडनकैर्यन्त्रैः पीड्यन्ते यत्र मानवाः देशात्तस्माज्जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालूकदेशश्च शल्मल्यायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचैर्यत्र पाट्यन्ते मानुषा देवदारुवत् तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामे वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशवक्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेऽस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव। अचला स्याद्यथा कृष्ण तथा कुरु वरप्रद। बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पास्यखिलं जगत् स्थितौ तथा समस्तेभ्यो दोषेभ्यो मां समुद्धर। कृष्णाच्युत हृषीकेश सर्वभूतेश केशव। महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभुं। यमलोकं न पश्येच्च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिर। महापातकजैर्घोरैर्मुच्यते सर्वकिल्बिषैः। आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परमं पदं। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात्। अन्ते सायुज्यमाप्नोति तद्विष्णोः परमं पदम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं। ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मुच्येत यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन्महाबाहो धर्मात्मन् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओङ्कारात्मन्नमस्तेऽस्तु ऋग्यजुः सामरूपिणे यज्ञात्मने नमस्तेऽस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूतजगत्पते नमस्ते सर्वलोकेश महापुरुषपूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कूटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसी श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरात् पाहि मां गरुडध्वज। असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भीपाकान्महादेव पाहि मां शरणागतम्। अवीचेः कालसूत्राच्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषात् पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इक्षुपीडनकैर्यन्त्रैः पीड्यन्ते यत्र मानवाः देशात्तस्माज्जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालूकदेशश्च शल्मल्यायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचैर्यत्र पाट्यन्ते मानुषा देवदारुवत् तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामे वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशवक्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेऽस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव। अचला स्याद्यथा कृष्ण तथा कुरु वरप्रद। बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशीर्षवान्। सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पास्यखिलं जगत् स्थितौ तथा समस्तेभ्यो दोषेभ्यो मां समुद्धर। कृष्णाच्युत हृषीकेश सर्वभूतेश केशव। महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभुं। यमलोकं न पश्येच्च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिर। महापातकजैर्घोरैर्मुच्यते सर्वकिल्बिषैः। आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परमं पदं। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात्। अन्ते सायुज्यमाप्नोति तद्विष्णोः परमं पदम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मुच्येत यमलोकैकशासनात्। तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन्महाबाहो धर्मात्मन् पाण्डुनन्दन। अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओङ्कारात्मन्नमस्तेऽस्तु ऋग्यजुः सामरूपिणे। यज्ञात्मने नमस्तेऽस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूतजगत्पते। नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च। नमस्ते स्वमुखायापि कूटस्थायाक्षराय च। अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे। प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरात् पाहि मां गरुडध्वज। असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भीपाकान्महादेव पाहि मां शरणागतम्। अवीचेः कालसूत्राच्च पाहि मां दुःखनाशन। शूच्यागारादम्बरीषात् पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इक्षुपीडनकैर्यन्त्रैः पीड्यन्ते यत्र मानवाः देशात् तस्माज्जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालूकदेशश्च शल्मल्यायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचैर्यत्र पाट्यन्ते मानुषा देवदारुवत् तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामे वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशवक्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेऽस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव अचला स्याद् यथा कृष्ण तथा कुरु वरप्रद। बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पास्यखिलं जगत् स्थितौ तथा समस्तेभ्यो दोषेभ्यो मां समुद्धर। कृष्णाच्युत हृषीकेश सर्वभूतेश केशव महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभुं यमलोकं न पश्येच्च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिर। महापातकजैर्घोरैर्मुच्यते सर्वकिल्बिषैः। आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परमं पदं। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात्। अन्ते सायुज्यमाप्नोति तद्विष्णोः परमं पदम्।